श्रीगणेशाय नमः। अथ श्रीगणपति अथर्वशीर्ष। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरूप गणादिं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितां तारेण ऋद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निश्चिद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः। एतदथर्वशीर्षं योधीते स ब्रह्म भूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वत्र सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायमधियानो दिवसकृतं पापं नाशयति प्रातरधियानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो पापो भवति सर्वत्राधियानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदमथर्वशीर्षमशिष्याय नो देयं
यो यदि मोहाद्दास्यति स पापीयान् भवति सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनश्नं जपति स विद्यावान् भवति इत्यथर्वणवाक्यम् ब्रह्माद्यावरणं विद्यान् न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति य एवं वेद इत्युपनिषत्। अथ श्री स्वर्णाकर्षण भैरव स्तोत्र। श्री मार्कण्डेय उवाच भगवन् प्रमथाधीश शिवतुल्य पराक्रम पूर्वमुक्तस्त्वया मन्त्रो भैरवस्य महात्मनः इदानीं श्रोतुमिच्छामि तस्य स्तोत्रमनुत्तमं तत्केनोक्तं पुरा स्तोत्रं पठनात् तस्य किं फलं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे नन्दिकेश्वर। नन्दिकेश्वर उवाच अयं प्रश्नो महाभागो लोकानामुपकारकः स्तोत्रं बटुकनाथस्य दुर्लभं भुवनत्रये सर्वपापप्रशमनं सर्वसम्पत्प्रदायकं दारिद्र्यनाशनं पुंसाम् आपदामपहारकम् अष्टैश्वर्यप्रदं नृणां पराजयविनाशनं महाकीर्तिप्रदं पुंसाम् असौन्दर्यविनाशनं स्वर्णाद्यष्टमहासिद्धिप्रदायकमनुत्तमं भक्तिमुक्तिप्रदं स्तोत्रं भैरवस्य महात्मनः महाभैरवभक्ताय सेविने निर्धनाय च निजभक्ताय वक्तव्यम् अन्यथा शापमाप्नुयात्। स्तोत्रमेतद्भैरवस्य ब्रह्मविष्णुशिवात्मकं शृणुस्व रुचितो ब्रह्मन् सर्वकामप्रदायकं विनियोगः। ॐ अस्य श्री स्वर्णाकर्षण भैरवस्तोत्रमन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप्छन्दः श्री स्वर्णाकर्षण भैरवदेवता ह्रीं बीजं क्लीं शक्तिः सह कीलकं मम दारिद्र्यनाशार्थे पाठे विनियोगः। ऋष्यादिन्यासः ब्रह्मर्षये नमः शिरसि अनुष्टुप्छन्दसे नमः मुखे स्वर्णाकर्षण भैरवाय नमः हृदि ह्रीं बीजाय नमः गुह्ये क्लीं शक्तये नमः पादयोः सह कीलकाय नमः नाभौ विनियोगाय नमः सर्वाङ्गे ह्रां ह्रीं ह्रूं इति करषडङ्गन्यासः करहृदयादिन्यासः ह्रां अङ्गुष्ठाभ्यां नमः हृदयाय नमः ह्रीं तर्जनीभ्यां नमः शिरसे स्वाहा ह्रूं मध्यमाभ्यां नमः शिखायै वषट् ह्रीं अनामिकाभ्यां नमः कवचाय हों ह्रौं कनिष्ठिकाभ्यां नमः नेत्रत्रयाय वषट् ह्रः करतलकरपृष्ठाभ्यां नमः अस्त्राय फट्। अथ ध्यानम् पारिजातद्रुमान्तारे स्थिते माणिक्यमण्डपे सिंहासनगतं वन्दे भैरवं स्वर्णदायकं गाङ्गेयपात्रं डमरूं त्रिशूलं वरं करहि सन्दधतं त्रिनेत्रं देव्यायुतं तप्तसुवर्णवर्णं
स्वर्णाकृशं भैरवमाश्रयामि मुद्रा कमण्डलुडमरु त्रिशूलवरमुद्रा दर्शयेत् मन्त्रः ॐ ऐं ह्रीं श्रीं ऐं श्रीं आपदुद्धारणाय ह्रां ह्रीं ह्रूं अजामलवद्धाय लोकेश्वराय स्वर्णाकर्षणभैरवाय मम दारिद्र्यविद्वेषणाय महाभैरवाय नमः श्रीं ह्रीं ऐं अथ स्तोत्र ॐ नमस्ते भैरवेशाय ब्रह्मविष्णुशिवात्मने नमस्त्रैलोक्यवन्द्याय वरदाय वरात्मने रत्नसिंहासनस्थाय दिव्याभरणशोभिने दिव्यमाल्यविभूषाय नमस्ते दिव्यमूर्तये नमस्ते नेकहस्ताय अनेकशिरसे नमः नमस्ते नेकनेत्राय अनेकविभवे नमः नमस्ते नेककण्ठाय अनेकांशाय ते नमः नमस्ते नेकपार्श्वाय नमस्ते दिव्यतेजसे अनेकायुधयुक्ताय अनेकसुरसेविने अनेकगुणयुक्ताय महादेवाय ते नमः नमो दारिद्र्यकालाय महासम्पत्प्रदायिने श्रीभैरवे संयुक्ताय त्रिलोकेशाय ते नमः दिगम्बर नमस्तुभ्यं दिव्यांगाय नमो नमः नमोस्तु दैत्यकालाय पापकालाय ते नमः सर्वज्ञाय नमस्तुभ्यं नमस्ते दिव्यचक्षुषे अजिताय नमस्तुभ्यं जितमित्राय ते नमः नमस्ते रुद्ररूपाय महावीराय ते नमः नमोऽस्त्वनन्तवीर्याय महाघोराय ते नमः नमस्ते घोरघोराय विश्वघोराय ते नमः नमः उग्राय शान्ताय भक्तानां शान्तिदायिने गुरवे सर्वलोकानां नमः प्रणवरूपिणे नमस्ते वाग्भवाख्याय दीर्घकामाय ते नमः नमस्ते कामराजाय योषितकामाय ते नमः दीर्घमायास्वरूपाय महामायाय ते नमः सृष्टिमायास्वरूपाय निसर्गसमयाय ते सुरलोकसुपूज्याय आपदुद्धारणाय च नमो नमो भैरवाय महादारिद्र्यनाशिने उन्मूलने कर्मठाय अलक्ष्म्याः सर्वदा नमः नमो अजामलवद्धाय नमो लोकेश्वराय ते स्वर्णाकर्षणशीलाय भैरवाय नमो नमः मम दारिद्र्यविद्वेषणाय लक्ष्याय ते नमो नमः नमो लोकत्रयेशाय स्वानन्दनिहिताय ते नमः श्रीबीजरूपाय सर्वकामप्रदायिने नमो महाभैरवाय श्रीभैरव नमो नमः धनाध्यक्ष नमस्तुभ्यं शरण्याय नमो नमः नमः प्रसन्नरूपाय आदिदेवाय ते नमः नमस्ते मन्त्ररूपाय नमस्ते मन्त्ररूपिणे नमस्ते स्वर्णरूपाय सुवर्णाय नमो नमः नमः सुवर्णवर्णाय महापुण्याय ते नमः नमः शुद्धाय बुद्धाय नमः संसारतारिणे नमो देवाय गुह्याय प्रचलाय नमो नमः नमस्ते बालरूपाय परेषां बलनाशिने नमस्ते स्वर्णसंस्थाय नमो भूतलवासिने नमः पातालवासाय अनाधाराय ते नमः नमो नमस्ते शान्ताय अनन्ताय नमो नमः द्विभुजाय नमस्तुभ्यं भुजत्रयसुशोभिने नमोऽणिमादिसिद्धाय स्वर्णहस्ताय ते नमः पूर्णचन्द्रप्रतीकाश
वदनाम्भोजशोभिने नमस्तेस्तु स्वरूपाय स्वर्णालङ्कारशोभिने नमः स्वर्णाकर्षणाय स्वर्णाभाय नमो नमः नमस्ते स्वर्णकण्ठाय स्वर्णाभाम्बरधारिणे स्वर्णसिंहासनस्थाय स्वर्णपादाय ते नमः नमः स्वर्णाभपादाय स्वर्णकाञ्चीसुशोभिने नमस्ते स्वर्णजङ्घाय भक्तकामदुघात्मने नमस्ते स्वर्णभक्ताय कल्पवृक्षस्वरूपिणे चिन्तामणिस्वरूपाय नमो ब्रह्मादिसेविने कल्पद्रुमाधः संस्थाय बहुस्वर्णप्रदायिने नमो हेमाकर्षणाय भैरवाय नमो नमः स्तवेनानेन सन्तुष्टो भवलोकेश भैरव पश्य मां करुणादृष्ट्या शरणागतवत्सल श्रीमहाभैरवस्येदं स्तोत्रमुक्तं सुदुर्लभं मन्त्रात्मकं महापुण्यं सर्वैश्वर्यप्रदायकं यः पठेन्नित्यमेकाग्रं पातकैः प्रमुच्यते लभते महतीं लक्ष्मीम् अष्टैश्वर्यमवाप्नुयात् चिन्तामणिमवाप्नोति धेनुकल्पतरुं ध्रुवं स्वर्णराशिमवाप्नोति शीघ्रमेव न संशयः त्रिसन्ध्यं यः पठेत् स्तोत्रं दशावृत्त्या नरोत्तमः स्वप्ने श्रीभैरवस्तस्य साक्षात् भूत्वा जगद्गुरुः स्वर्णराशि ददात्यस्यै तत्क्षणं नात्र संशयः अष्टावृत्त्या पठेत् यस्तु सन्ध्यायां वा नरोत्तमं लभते सकलान् कामान् सप्ताहान्नात्र संशयः सर्वदः यः पठेत् स्तोत्रं भैरवस्य महात्मनः लोकत्रयं वशीकुर्यात् अचलां लक्ष्मीमवाप्नुयात् न भयं विद्यते क्वापि विषभूतादिसम्भवं म्रियते शत्रवस्तस्य अलक्ष्मीनाशमाप्नुयात् अक्षयं लभते सौख्यं सर्वदा मान उत्तमः अष्टपञ्चाद्वर्णाढ्यो मन्त्रराजः प्रकीर्तितः दारिद्र्यदुःखशमनः स्वर्णाकर्षणकारकः य येन सञ्चयेत् धीमान् स्तोत्रं वा प्रपठेत् सदा महाभैरवसायुज्यं सोऽन्तकाले लभेत् ध्रुवम् अथ श्री भैरव कवचम् ॐ सहस्रारे महाचक्रे कर्पूरधवले गुरुः पातु मां बटुको देवो भैरवः सर्वकर्मसु पूर्वस्यामसिताङ्गो मां दिशि रक्षतु सर्वदा आग्नेयां चरुरुः पातु दक्षिणे चण्डभैरवः नैरृत्यां क्रोधनः पातु उन्मत्तः पातु पश्चिमे वायव्यां मां कपाली च नित्यं पायात् सुरेश्वरः भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारः भैरवः पायात् ईशान्यां च महेश्वरः ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः सद्यो जातस्तु मां पायात् सर्वतो देवसेवितः रामदेवो वनान्ते च वने घोरस्तथावतु जले तत्पुरुषः पातु स्थले ईशान एव च डाकिनी पुत्रकः पातु पुत्रान् मे सर्वतः प्रभुः हाकिनी पुत्रकः पातु दारास्तु लाकिनी सुतः पातु शाकिनिका पुत्रः सैन्यं वै कालभैरवः मालिनी पुत्रकः पातु पशून् श्वान् गजांस्तथा महाकालो वतु क्षेत्रं श्रियं मे सर्वतो गिरा वाद्यं वाद्यप्रियः पातु भैरवो नित्यसम्पदा अथ श्री कालभैरवाष्टकम्
देवराजसेव्यमान पावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवं भजे भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथ कालभैरवं भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथ कालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिक्वणन्मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथ कालभैरवं भजे धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभों स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथ कालभैरवं भजे रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालदंष्ट्रमोक्षदं काशिकापुराधिनाथ कालभैरवं भजे अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकाधरं काशिकापुराधिनाथ कालभैरवं भजे भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभों नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथ कालभैरवं भजे कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम् श्रीगणपति कालभैरव देवार्पणमस्तु अथ श्रीगणपति अथर्वशीर्षम् ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्थात्रयातीतः
त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरूप गणादिं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितां तारेण रिद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निश्चिद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः। एतदथर्वशीर्षं योधीते स ब्रह्म भूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वत्र सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायमधियानो दिवसकृतं पापं नाशयति प्रातरधियानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो पापो भवति सर्वत्राधियानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदमथर्वशीर्षमशिष्याय न देयं यो यदि मोहाद्दास्यति स पापीयान् भवति सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनश्नं जपति स विद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यान् न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यग्ग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति य एवं वेद इत्युपनिषत्। अथ श्री स्वर्णाकर्षण भैरव स्तोत्र। श्री मार्कण्डेय उवाच भगवन् प्रमथाधीश शिवतुल्यपराक्रम पूर्वमुक्तस्त्वया मन्त्रो भैरवस्य महात्मनः इदानीं श्रोतुमिच्छामि तस्य स्तोत्रमनुत्तमं
तत्केनोक्तं पुरा स्तोत्रं पठनात् तस्य किं फलम् तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे नन्दिकेश्वर। नन्दिकेश्वर उवाच अयं प्रश्नो महाभागो लोकानामुपकारकः स्तोत्रं बटुकनाथस्य दुर्लभं भुवनत्रये सर्वपापप्रशमनं सर्वसम्पत्प्रदायकं दारिद्र्यनाशनं पुंसाम् आपदामपहारकम् अष्टैश्वर्यप्रदं नृणां पराजयविनाशनं महाकीर्तिप्रदं पुंसाम् असौन्दर्यविनाशनं स्वर्णाद्यष्टमहासिद्धिप्रदायकमनुत्तमम् भक्तिमुक्तिप्रदं स्तोत्रं भैरवस्य महात्मनः महाभैरवभक्ताय सेविने निर्धनाय च निजभक्ताय वक्तव्यम् अन्यथा शापमाप्नुयात् स्तोत्रमेतद्भैरवस्य ब्रह्मविष्णुशिवात्मकं शृणुस्व रुचितो ब्रह्मन् सर्वकामप्रदायकं विनियोगः ॐ अस्य श्री स्वर्णाकर्षण भैरवस्तोत्रमन्त्रस्य ब्रह्मा ऋषिः अनुष्टुपच्छन्दः श्री स्वर्णाकर्षण भैरवदेवता ह्रीं बीजं क्लीं शक्तिः सह कीलकं मम दारिद्र्यनाशार्थे पाठे विनियोगः ऋष्यादिन्यासः ब्रह्मर्षये नमः शिरसि अनुष्टुपच्छन्दसे नमः मुखे स्वर्णाकर्षण भैरवाय नमः हृदि ह्रीं बीजाय नमः गुह्ये क्लीं शक्तये नमः पादयोः सह कीलकाय नमः नाभौ विनियोगाय नमः सर्वाङ्गे ह्रां ह्रीं ह्रूं इति करषडङ्गन्यासः करहृदयादिन्यासः ह्रां अङ्गुष्ठाभ्यां नमः हृदयाय नमः ह्रीं तर्जनीभ्यां नमः शिरसे स्वाहा ह्रूं मध्यमाभ्यां नमः शिखायै वषट् ह्रीं अनामिकाभ्यां नमः कवचाय हों ह्रौं कनिष्ठिकाभ्यां नमः नेत्रत्रयाय वषट् ह्रः करतलकरपृष्ठाभ्यां नमः अस्त्राय फट् अथ ध्यानम् पारिजातद्रुमान्तारे स्थिते माणिक्यमण्डपे सिंहासनगतं वन्दे भैरवं स्वर्णदायकं गाङ्गेयपात्रं डमरूं त्रिशूलं वरं करहि सन्दधतं त्रिनेत्रं देव्यायुतं तप्तसुवर्णवर्णं स्वर्णाकृशं भैरवमाश्रयामि मुद्रा कमण्डलु डमरु त्रिशूलवरमुद्रा दर्शयेत् मन्त्रः ॐ ऐं ह्रीं श्रीं ऐं श्रीं आपदुद्धारणाय ह्रां ह्रीं ह्रूं अजामलवद्धाय लोकेश्वराय स्वर्णाकर्षणभैरवाय मम दारिद्र्यविद्वेषणाय महाभैरवाय नमः श्रीं ह्रीं ऐं अथ स्तोत्रम् ॐ नमस्ते भैरवेशाय ब्रह्मविष्णुशिवात्मने नमस्त्रैलोक्यवन्द्याय वरदाय वरात्मने रत्नसिंहासनस्थाय दिव्याभरणशोभिने दिव्यमाल्यविभूषाय नमस्ते दिव्यमूर्तये नमस्तेनेकहस्ताय अनेकशिरसे नमः नमस्तेनेकनेत्राय अनेकविभवे नमः नमस्तेनेककण्ठाय अनेकांशाय ते नमः नमस्तेनेकपार्श्वाय नमस्ते दिव्यतेजसे अनेकायुधयुक्ताय अनेकसुरसेविने अनेकगुणयुक्ताय महादेवाय ते नमः नमो दारिद्र्यकालाय महासम्पत्प्रदायिने श्रीभैरवे संयुक्ताय त्रिलोकेशाय ते नमः दिगम्बर नमस्तुभ्यं दिव्यांगाय नमो नमः नमोस्तु दैत्यकालाय पापकालाय ते नमः
सर्वज्ञाय नमस्तुभ्यं नमस्ते दिव्यचक्षुषे अजिताय नमस्तुभ्यं जितमित्राय ते नमः नमस्ते रुद्ररूपाय महावीराय ते नमः नमोऽस्त्वनन्तवीर्याय महाघोराय ते नमः नमस्ते घोरघोराय विश्वघोराय ते नमः नमः उग्राय शान्ताय भक्तानां शान्तिदायिने गुरवे सर्वलोकानां नमः प्रणवरूपिणे नमस्ते वाग्भवाख्याय दीर्घकामाय ते नमः नमस्ते कामराजाय योषितकामाय ते नमः दीर्घमायास्वरूपाय महामायाय ते नमः सृष्टिमायास्वरूपाय निसर्गसमयाय ते सुरलोकसुपूज्याय आपदुद्धारणाय च नमो नमो भैरवाय महादारिद्र्यनाशिने उन्मूलने कर्मठाय अलक्ष्म्याः सर्वदा नमः नमो अजामलवद्धाय नमो लोकेश्वराय ते स्वर्णाकर्षणशीलाय भैरवाय नमो नमः मम दारिद्र्यविद्वेषणाय लक्ष्याय ते नमो नमः नमो लोकत्रयेशाय स्वानन्दनिहिताय ते नमः श्रीबीजरूपाय सर्वकामप्रदायिने नमो महाभैरवाय श्रीभैरव नमो नमः धनाध्यक्ष नमस्तुभ्यं शरण्याय नमो नमः नमः प्रसन्नरूपाय आदिदेवाय ते नमः नमस्ते मन्त्ररूपाय नमस्ते मन्त्ररूपिणे नमस्ते स्वर्णरूपाय सुवर्णाय नमो नमः नमः सुवर्णवर्णाय महापुण्याय ते नमः नमः शुद्धाय बुद्धाय नमः संसारतारिणे नमो देवाय गुह्याय प्रचलाय नमो नमः नमस्ते बालरूपाय परेशां बलनाशिने नमस्ते स्वर्णसंस्थाय नमो भूतलवासिने नमः पातालवासाय अनाधाराय ते नमः नमो नमस्ते शान्ताय अनन्ताय नमो नमः द्विभुजाय नमस्तुभ्यं भुजत्रयसुशोभिने नमोऽणिमादिसिद्धाय स्वर्णहस्ताय ते नमः पूर्णचन्द्रप्रतीकाश वदनाम्भोजशोभिने नमस्तेस्तु स्वरूपाय स्वर्णालङ्कारशोभिने नमः स्वर्णाकर्षणाय स्वर्णाभाय नमो नमः नमस्ते स्वर्णकण्ठाय स्वर्णाभाम्बरधारिणे स्वर्णसिंहासनस्थाय स्वर्णपादाय ते नमः नमः स्वर्णाभपादाय स्वर्णकाञ्चीसुशोभिने नमस्ते स्वर्णजङ्घाय भक्तकामदुघात्मने नमस्ते स्वर्णभक्ताय कल्पवृक्षस्वरूपिणे चिन्तामणिस्वरूपाय नमो ब्रह्मादिसेविने कल्पद्रुमाधः संस्थाय बहुस्वर्णप्रदायिने नमो हेमाकर्षणाय भैरवाय नमो नमः स्तवेनानेन सन्तुष्टो भवलोकेश भैरव पश्य मां करुणादृष्ट्या शरणागतवत्सल श्रीमहाभैरवस्येदं स्तोत्रमुक्तं सुदुर्लभं मन्त्रात्मकं महापुण्यं सर्वैश्वर्यप्रदायकं यः पठेन्नित्यमेकाग्रं पातकैः प्रमुच्यते लभते महतीं लक्ष्मीम् अष्टैश्वर्यमवाप्नुयात् चिन्तामणिमवाप्नोति धेनुकल्पतरुं ध्रुवं स्वर्णराशिमवाप्नोति शीघ्रमेव न संशयः त्रिसन्ध्यं यः पठेत् स्तोत्रं दशावृत्त्या नरोत्तमः स्वप्ने श्रीभैरवस्तस्य
साक्षात् भूत्वा जगद्गुरुः स्वर्णराशि ददात्यस्यै तत्क्षणं नात्र संशयः अष्टावृत्या पठेत् यस्तु सन्ध्यायां वा नरोत्तमं लभते सकलान् कामान् सप्ताहान्नात्र संशयः सर्वदः यः पठेत् स्तोत्रं भैरवस्य महात्मना लोकत्रयं वशीकुर्यात् अचलां लक्ष्मीमवाप्नुयात् न भयं विद्यते क्वापि विषभूतादिसम्भवं म्रियते शत्रवस्तस्य अलक्ष्मीनाशमाप्नुयात् अक्षयं लभते सौख्यं सर्वदा मान उत्तमः अष्टपञ्चाद्वर्णाढ्यो मन्त्रराजः प्रकीर्तितः दारिद्र्यदुःखशमनः स्वर्णाकर्षणकारकः य एन सञ्चयेत् धीमान् स्तोत्रं वा प्रपठेत् सदा महाभैरवसायुज्यं सोऽन्तकाले लभेत् ध्रुवम् अथ श्री भैरव कवचम् ॐ सहस्रारे महाचक्रे कर्पूरधवले गुरुः पातु मां बटुको देवो भैरवः सर्वकर्मसु पूर्वस्यामसिताङ्गो मां दिशि रक्षतु सर्वदा आग्नेयां चरुरुः पातु दक्षिणे चण्डभैरवः नैरृत्यां क्रोधनः पातु उन्मत्तः पातु पश्चिमे वायव्यां मां कपाली च नित्यं पायात् सुरेश्वरः भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारः भैरवः पायात् ईशान्यां च महेश्वरः ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः सद्यो जातस्तु मां पायात् सर्वतो देवसेवितः रामदेवो वनान्ते च वने घोरस्तथावतु जले तत्पुरुषः पातु स्थले ईशान एव च डाकिनी पुत्रकः पातु पुत्रान्मे सर्वतः प्रभुः हाकिनी पुत्रकः पातु दारास्तु लाकिनी सुतः पातु शाकिनिका पुत्रः सैन्यं वै कालभैरवः मालिनी पुत्रकः पातु पशून् श्वान् गजांस्तथा महाकालो वतु क्षेत्रं श्रियं मे सर्वतो गिरा वाद्यं वाद्यप्रियः पातु भैरवो नित्यसम्पदा अथ श्री कालभैरवाष्टकम् देवराजसेव्यमान पावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवं भजे भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथ कालभैरवं भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथ कालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिक्वणन् मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथ कालभैरवं भजे धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभों स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथ कालभैरवं भजे रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं
मृत्युदर्पनाशनं करालदंष्ट्रमोक्षदं काशिकापुराधिनाथ कालभैरवं भजे अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकाधरं काशिकापुराधिनाथ कालभैरवं भजे भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभों नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथ कालभैरवं भजे कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम् श्रीगणपति कालभैरव देवार्पणमस्तु। अथ श्रीगणपति अथर्वशीर्षम्। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरूप गणादिं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितां तारेण रिद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निश्चिद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतं
आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः। एतदथर्वशीर्षं योधीते स ब्रह्म भूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वत्र सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायमधियानो दिवसकृतं पापं नाशयति प्रातरधियानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो पापो भवति सर्वत्राधियानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदमथर्वशीर्षमशिष्याय न देयं यो यदि मोहाद्दास्यति स पापीयान् भवति सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनश्नं जपति स विद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यान् न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साध्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यग्ग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति य एवं वेद इत्युपनिषत्। अथ श्री स्वर्णाकर्षण भैरव स्तोत्र। श्री मार्कण्डेय उवाच भगवन् प्रमथाधीश शिवतुल्यपराक्रम पूर्वमुक्तस्त्वया मन्त्रो भैरवस्य महात्मनः इदानीं श्रोतुमिच्छामि तस्य स्तोत्रमनुत्तमं तत्केनोक्तं पुरा स्तोत्रं पठनात् तस्य किं फलं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे नन्दिकेश्वर। नन्दिकेश्वर उवाच अयं प्रश्नो महाभागो लोकानामुपकारकः स्तोत्रं बटुकनाथस्य दुर्लभं भुवनत्रये सर्वपापप्रशमनं सर्वसम्पत्प्रदायकं दारिद्र्यनाशनं पुंसाम् आपदामपहारकम् अष्टैश्वर्यप्रदं नृणां पराजयविनाशनं महाकीर्तिप्रदं पुंसाम् असौन्दर्यविनाशनं स्वर्णाद्यष्टमहासिद्धिप्रदायकमनुत्तमं भक्तिमुक्तिप्रदं स्तोत्रं भैरवस्य महात्मनः महाभैरवभक्ताय सेविने निर्धनाय च निजभक्ताय वक्तव्यम् अन्यथा शापमाप्नुयात्। स्तोत्रमेतद्भैरवस्य ब्रह्मविष्णुशिवात्मकं शृणुस्व रुचितो ब्रह्मन् सर्वकामप्रदायकं विनियोगः। ॐ अस्य श्री स्वर्णाकर्षण भैरवस्तोत्रमन्त्रस्य ब्रह्मा ऋषिः अनुष्टुपच्छन्दः श्री स्वर्णाकर्षण भैरवदेवता ह्रीं बीजं क्लीं शक्तिः सह कीलकं मम दारिद्र्यनाशार्थे पाठे विनियोगः। ऋष्यादिन्यासः ब्रह्मर्षये नमः शिरसि
अनुष्टुपच्छन्दसे नमः मुखे स्वर्णाकर्षणभैरवाय नमः हृदि ह्रीं बीजाय नमः गुह्ये क्लीं शक्तये नमः पादयोः सह कीलकाय नमः नाभौ विनियोगाय नमः सर्वाङ्गे ह्रां ह्रीं ह्रूं इति करषडङ्गन्यासः करहृदयादिन्यासः ह्रां अङ्गुष्ठाभ्यां नमः हृदयाय नमः ह्रीं तर्जनीभ्यां नमः शिरसे स्वाहा ह्रूं मध्यमाभ्यां नमः शिखायै वषट् ह्रीं अनामिकाभ्यां नमः कवचाय हों ह्रौं कनिष्ठिकाभ्यां नमः नेत्रत्रयाय वषट् ह्रः करतलकरपृष्ठाभ्यां नमः अस्त्राय फट् अथ ध्यानम् पारिजातद्रुमान्तारे स्थिते माणिक्यमण्डपे सिंहासनगतं वन्दे भैरवं स्वर्णदायकम् गाङ्गेयपात्रं डमरूं त्रिशूलं वरं करैः सन्दधतं त्रिनेत्रं देव्यायुतं तप्तसुवर्णवर्णं स्वर्णाकृशं भैरवमाश्रयामि मुद्रा कमण्डलुडमरु त्रिशूलवरमुद्रा दर्शयेत् मन्त्रः ॐ ऐं ह्रीं श्रीं ऐं श्रीं आपदुद्धारणाय ह्रां ह्रीं ह्रूं अजामलवद्धाय लोकेश्वराय स्वर्णाकर्षणभैरवाय मम दारिद्र्यविद्वेषणाय महाभैरवाय नमः श्रीं ह्रीं ऐं अथ स्तोत्रम् ॐ नमस्ते भैरवेशाय ब्रह्मविष्णुशिवात्मने नमस्त्रैलोक्यवन्द्याय वरदाय वरात्मने रत्नसिंहासनस्थाय दिव्याभरणशोभिने दिव्यमाल्यविभूषाय नमस्ते दिव्यमूर्तये नमस्तेनेकहस्ताय अनेकशिरसे नमः नमस्तेनेकनेत्राय अनेकविभवे नमः नमस्तेनेककण्ठाय अनेकांशाय ते नमः नमस्तेनेकपार्श्वाय नमस्ते दिव्यतेजसे अनेकायुधयुक्ताय अनेकसुरसेविने अनेकगुणयुक्ताय महादेवाय ते नमः नमो दारिद्र्यकालाय महासम्पत्प्रदायिने श्रीभैरवे संयुक्ताय त्रिलोकेशाय ते नमः दिगम्बर नमस्तुभ्यं दिव्यांगाय नमो नमः नमोस्तु दैत्यकालाय पापकालाय ते नमः सर्वज्ञाय नमस्तुभ्यं नमस्ते दिव्यचक्षुषे अजिताय नमस्तुभ्यं जितमित्राय ते नमः नमस्ते रुद्ररूपाय महावीराय ते नमः नमोऽस्त्वनन्तवीर्याय महाघोराय ते नमः नमस्ते घोरघोराय विश्वघोराय ते नमः नमः उग्राय शान्ताय भक्तानां शान्तिदायिने गुरवे सर्वलोकानां नमः प्रणवरूपिणे नमस्ते वाग्भवाख्याय दीर्घकामाय ते नमः नमस्ते कामराजाय योषितकामाय ते नमः दीर्घमायास्वरूपाय महामायाय ते नमः सृष्टिमायास्वरूपाय निसर्गसमयाय ते सुरलोकसुपूज्याय आपदुद्धारणाय च नमो नमो भैरवाय महादारिद्र्यनाशिने उन्मूलने कर्मठाय अलक्ष्म्याः सर्वदा नमः नमो अजामलवद्धाय नमो लोकेश्वराय ते स्वर्णाकर्षणशीलाय भैरवाय नमो नमः मम दारिद्र्यविद्वेषणाय लक्ष्याय ते नमो नमः नमो लोकत्रयेशाय स्वानन्दनिहिताय ते नमः श्रीबीजरूपाय सर्वकामप्रदायिने नमो महाभैरवाय श्रीभैरव नमो नमः
धनाध्यक्ष नमस्तुभ्यं शरण्याय नमो नमः नमः प्रसन्नरूपाय आदिदेवाय ते नमः नमस्ते मन्त्ररूपाय नमस्ते मन्त्ररूपिणे नमस्ते स्वर्णरूपाय सुवर्णाय नमो नमः नमः सुवर्णवर्णाय महापुण्याय ते नमः नमः शुद्धाय बुद्धाय नमः संसारतारिणे नमो देवाय गुह्याय प्रचलाय नमो नमः नमस्ते बालरूपाय परेषां बलनाशिने नमस्ते स्वर्णसंस्थाय नमो भूतलवासिने नमः पातालवासाय अनाधाराय ते नमः नमो नमस्ते शान्ताय अनन्ताय नमो नमः द्विभुजाय नमस्तुभ्यं भुजत्रयसुशोभिने नमोऽणिमादिसिद्धाय स्वर्णहस्ताय ते नमः पूर्णचन्द्रप्रतीकाश वदनाम्भोजशोभिने नमस्तेस्तु स्वरूपाय स्वर्णालङ्कारशोभिने नमः स्वर्णाकर्षणाय स्वर्णाभाय नमो नमः नमस्ते स्वर्णकण्ठाय स्वर्णाभाम्बरधारिणे स्वर्णसिंहासनस्थाय स्वर्णपादाय ते नमः नमः स्वर्णाभपादाय स्वर्णकाञ्चीसुशोभिने नमस्ते स्वर्णजङ्घाय भक्तकामदुघात्मने नमस्ते स्वर्णभक्ताय कल्पवृक्षस्वरूपिणे चिन्तामणिस्वरूपाय नमो ब्रह्मादिसेविने कल्पद्रुमाधः संस्थाय बहुस्वर्णप्रदायिने नमो हेमाकर्षणाय भैरवाय नमो नमः स्तवेनानेन सन्तुष्टो भवलोकेश भैरव पश्य मां करुणादृष्ट्या शरणागतवत्सल श्रीमहाभैरवस्येदं स्तोत्रमुक्तं सुदुर्लभं मन्त्रात्मकं महापुण्यं सर्वैश्वर्यप्रदायकं यः पठेन्नित्यमेकाग्रं पातकैः प्रमुच्यते लभते महतीं लक्ष्मीम् अष्टैश्वर्यमवाप्नुयात् चिन्तामणिमवाप्नोति धेनुकल्पतरुं ध्रुवं स्वर्णराशिमवाप्नोति शीघ्रमेव न संशयः त्रिसन्ध्यं यः पठेत् स्तोत्रं दशावृत्त्या नरोत्तमः स्वप्ने श्रीभैरवस्तस्य साक्षात् भूत्वा जगद्गुरुः स्वर्णराशि ददात्यस्यै तत्क्षणं नात्र संशयः अष्टावृत्त्या पठेत् यस्तु सन्ध्यायां वा नरोत्तमं लभते सकलान् कामान् सप्ताहान्नात्र संशयः सर्वदः यः पठेत् स्तोत्रं भैरवस्य महात्मना लोकत्रयं वशीकुर्यात् अचलां लक्ष्मीमवाप्नुयात् न भयं विद्यते क्वापि विषभूतादिसम्भवं म्रियते शत्रवस्तस्य अलक्ष्मीनाशमाप्नुयात् अक्षयं लभते सौख्यं सर्वदा मान उत्तमः अष्टपञ्चाद्वर्णाढ्यो मन्त्रराजः प्रकीर्तितः दारिद्र्यदुःखशमनः स्वर्णाकर्षणकारकः य एन सञ्चयेद्धीमान् स्तोत्रं वा प्रपठेत् सदा महाभैरवसायुज्यं सोऽन्तकाले लभेत् ध्रुवम् अथ श्री भैरव कवचम् ॐ सहस्रारे महाचक्रे कर्पूरधवले गुरुः पातु मां बटुको देवो भैरवः सर्वकर्मसु पूर्वस्यामसिताङ्गो मां दिशि रक्षतु सर्वदा आग्नेयां चरुरुः पातु दक्षिणे चण्डभैरवः नैरृत्यां क्रोधनः पातु उन्मत्तः पातु पश्चिमे वायव्यां मां कपाली च नित्यं पायात् सुरेश्वरः भीषणो भैरवः पातु
उत्तरास्यां तु सर्वदा संहारः भैरवः पायात् ईशान्यां च महेश्वरः ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः सद्यो जातस्तु मां पायात् सर्वतो देवसेवितः रामदेवो वनान्ते च वने घोरस्तथावतु जले तत्पुरुषः पातु स्थले ईशान एव च डाकिनी पुत्रकः पातु पुत्रान् मे सर्वतः प्रभुः हाकिनी पुत्रकः पातु दारास्तु लाकिनी सुतः पातु शाकिनिका पुत्रः सैन्यं वै कालभैरवः मालिनी पुत्रकः पातु पशून् श्वान् गजांस्तथा महाकालो वतु क्षेत्रं श्रियं मे सर्वतो गिरा वाद्यं वाद्यप्रियः पातु भैरवो नित्यसम्पदा। अथ श्री कालभैरवाष्टकम्। देवराजसेव्यमान पावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवं भजे भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथ कालभैरवं भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथ कालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिक्वणन् मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथ कालभैरवं भजे धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभों स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथ कालभैरवं भजे रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालदंष्ट्रमोक्षदं काशिकापुराधिनाथ कालभैरवं भजे अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकाधरं काशिकापुराधिनाथ कालभैरवं भजे भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभों नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथ कालभैरवं भजे कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम् श्रीगणपति कालभैरव देवार्पणमस्तु।